समरे चित्रया स्थितं रावणं जाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्य पवित्राममगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणुभुभ्यः सनातनं येन सर्वानरीवत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनमायुर्वर्धनमुत्तमं लक्ष्मीमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वं तं भास्करं भुवनेश्वरं सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः येष देवासुरगणान् लोकान् पातिकवस्त्रिभिः येष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनधक्कालो यमः सोमो गणापतिः पितरो सवत्साच्च यश्विनो मरुतो मरुः वायुर्वह्निः प्रजापतिः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषागमस्तिमान् सुवर्णसदृशो भानुः हिरण्यलीलादिवाकरः हरिदर्श सहस्राब्जी सप्तसप्तग्रहैषिमान् तिमिरोन्मथनस्रम्भो स्रष्टा मार्ताण्डः अंशुमान् हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः व्योमनादस्तमो भेदी रुद्यजित्सामपारकः धनवृष्टिरवामित्रो विद्यवीथी प्लवङ्गमः आतपे मण्डली मृत्युः पिङ्गलः सर्वतापनः कविर्विश्वो महा